भूतानि समागतानि भूमानि वायानि वांतलिंगे दंभेव भूतादुमनाभवन्तु अतो विदग्गच्छदुनन्तु बाधितं समाधिनाथेन समो न विज्ञते इदं विदं मे रतनं प्रणीतं एतेन दज्जेन सुवद्दे भावयन्ति गम्भीरपन्येन सुचेतितानि किञ्चापि ते हन्ति न ते भवङ्गट्टमङ्गादियङ्ति धं विदङ्गे रतनं प्रणीतं एतेन सज्जेन सः वत्सदर्शन सम्पदाय दयसुदं माजयिता भवन्ति दग्गाय दिट्टे श्रीराब्बदं वापि यदत्ति किञ्चि चतुःपायै च विप्रमुन्तो यचापि दानानि अभव इदं विदङ्गे रतनं प्रणीतं एतेन सज्जेन किञ्चापि लोकं मङ्करोति पापकं कायेन वाचा उदते तदा वा बभ अबब्धादिष्टपदर्थवृन्दायिधं विदङ्गे रतनं प्रणीतं एतेन वनभगुम्बे यथा बुद्धिदङ्गे किं माणवासे पटमग्निं किं मे ततोपमं धम्मवरं निब्बानगामिं परमं हितायै धं विबुद्धे रतनं सुवद्यतो वरो वरन्यो वरदो वराहरो पुराणं नवन्नद्धि सम्भवं विरद्धचिन्तायति के भवन्मिं ते कीन बीजाभिरुल्लिख्यन्त निब्बन्ति धीरायतायं प्रदीप रतनं प्रणीतं एतेन तच्चेन सुवद्यतु यानि दभूतानि समागतानि पुम्मानि वाया तथागतं देवमनुजपूजितं बुद्धं नमस्साम सुवद्यतु यानि दभूतानि पुम्मानि वायानि वाङ्गदलिङ्गे तथागतं देवमनुजपूजितं धम्मं
यानी भूतानि समागतानि ब्रह्माणि वायानि वन्दलिङ्गे तथागतं देवं संघं नमस्सामि सुवत्तयोतु भूतानि समागतानि ब्रह्माणि वायानि वन्दलिङ्गे अम्भेव भूतागुमनाभवन्तु अतो विदग्गच्च सुनन्तु बाधितम् येतेन तज्जेन सुवद्यातु यं बुद्धतिष्ठो परिवह्नयेतु चिन्समाधिमानं समाधिनाथेन समो न विद्यते इदं विदं मे रतनं प्रणीतं येतेन तज्जेन सुवद्यातु भावयन्ति गम्भीरपन्येन सुदेदितानि किञ्चापि ते हन्ति न ते भवङ्गट्टमङ्गादि हन्ति धं विदङ्गे रतनं वनीतं एतेन सज्जेन सः वत्सदर्शन सम्पदाय श्रीलब्धं वापि यदत्ति किञ्चि चतुःपायै च विप्रमुन्तो यचापि दानानि अभव इदं विदङ्गे रतनं प्रणीतं एतेन सज्जेन किञ्चापि लोकं मङ्करोति पापकं कायेन वाचा उदते तदा वा अभवदादिष्टपदस्य उन्दायिधं विदङ्गे रतनं प्रणीतं एतेन वनभगुम्बे यथा बुद्धिदङ्गे किं माणवासे पटमग्निं किं मे ततोपमं धम्मवरं निब्बानगामिं परमं हितायै धं विबुद्धे रतनं सुवद्यातु वरो वरन्यो वरदो वराहरो पुराणं नवन्नद्धि सम्भवं विरद्धचिन्तायति के भवन्मिं ते कीन बीजाभिरुल्लिच्छन्त निब्बन्ति धीरायतायं प्रदीप रतनं प्रणीतं एतेन तच्चेन सुवद्यातु यानि भूतानि समागतानि ब्रह्माणि वायानि तथागतं देवमनुजपूजितं बुद्धं नमस्सामि सुवद्यातु यानि भूतानि
भूतानि समागतानि भुम्मानि वायानि वांतलिंगे दाम्भेव भूतादुमनाभवन्तु अतो विदग्गच्छसुनन्तु बाधितम् समाधिनाथेन समो न विज्ञते इदं विदं मे रतनं प्रणीतं एतेन दज्जेन सुवद्दे अड्डदतं प्रदन्तो जद्धारि एतानि युगानि।